सरणिरिव सीमन्तसरणिः वहन्ती सिन्धूरं प्रबलकबरी भारतिमिरा द्विषामृन्निर्बन्धीकृतमिव नवीनार्ककिरणम् अराळैः सा भाव्या दलिकलभसश्रीभिरलकैः परितन्ते वक्त्रं परिहसति पङ्केरुहरुचिम् दरस्मेरे यस्मिन् दशनरुचि किञ्जल्करुचिरे सुगन्धौ माद्यन्ति स्मरदहनचक्षुर्मधुलिहः ललाटं लावण्यद्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलं विपर्यासन्न्यासादुभयमपि सम्भूय च मिदः सुधालेपस्यूतिः परिणमतिराकाहिमकरः स्थगयति निगूढान्तरमुमे अहसूते सव्यं तव नयनमर्कात्मकतया प्रिया मां वामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिर्दरदलित हेमाम्बुजरुचिः समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरीं विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधारा किमपि मधुरा भोगवत्यो भीता सरसिरुह सौभाग्यजननीं सखीषु स्मेराते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यर्णं गरुतैव पक्ष्म पुनः स्रष्टुं देवान् द्रुहिण हरिरुद्रानुपरसत्वं बिभ्रत्तम इति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीन हृदये तवापर्णे कर्णे जपनयन पैशून्यचकिताः विलीयन्ते तो ये नियतमनिमेषाश्यफरिकाः इयं च श्रीर्बद्धच्छदपुटकवाटं कुवलयं जहाति प्रत्यूषे निशि च विघटय्य प्रविशति दृशाद्राघीयस्य दरदलितनीलोत्पलरुचा दवीयां संदीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता वने वा हर्म्ये वा समकर निपातो हि मकरः।